शुक्रस्य छन्दश्छन्दश्शुक्रस्य पात्रं पात्रको शुक्रस्य छन्दश्छन्दश्शुक्रस्य पात्रं पात्रको शुक्रस्य पात्रमस्यसि पात्रको शुक्रस्य पात्रमसि पात्रमस्यसि पात्रं पात्रमसि चन्द्रमाश्चन्द्रमासि पात्रं पात्रमसि चन्द्रमाः अधिचन्द्रमा अस्यसि चन्द्रमा देवता देवता चन्द्रमा अस्यसि चन्द्रमा देवता चन्द्रमा देवता देवता चन्द्रमाश्चन्द्रमा देवता सतो बृहति देवता चन्द्रमाश्चन्द्रमा देवता सतो बृहति देवता सतो बृहति देवता सतो बृहति छन्दश्छन्दः सतो बृहति देवता सतो बृहति छन्दः सतो बृहति छन्दश्छन्दः सतो बृहति छन्दो मन्थिनश्छन्दः सतो बृहति छन्दो मन्थिनः सतो बृहतीति सतः बृहति छन्दो मन्थिनश्छन्दश्छन्दो मन्थिनः पात्रं मन्थिनश्छन्दश्छन्दो मन्थिनः पात्रं मन्थिनः पात्रमस्यसि पात्रं मन्थिनः पात्रमसि पात्रमस्यसि पात्रं पात्रमसि विश्वेऽसि पात्रं पात्रमसि विश्वे विश्वेऽस्यसि विश्वे देवा विश्वेऽस्यसि विश्वे देवाः विश्वे देवा विश्वे देवा देवता विश्वे देवा देवता देवतोष्ण्यः देवता देवतोष्ण्यः देवतोष्ण्यः छन्दश्छन्द उष्ण्यः देवता देवतोष्ण्यः छन्दः उष्ण्यः छन्दश्छन्द उष्ण्योष्ण्यः छन्द आग्रयणस्य छन्द उष्ण्योष्ण्यः छन्द आग्रयणस्य छन्द आग्रयणस्य छन्दश्छन्द आग्रयणस्य पात्रमाग्रयणस्य छन्दश्छन्द आग्रयणस्य पात्रम् आग्रयणस्य पात्रमाग्रयणस्य पात्रमस्यसि पात्रमाग्रयणस्य पात्रमसि पात्रमस्यसि पात्रं पात्रमसीन्द्र इन्द्रोऽसि पात्रं पात्रमसीन्द्रः असेन्द्र इन्द्रोऽस्यसीन्द्रो देवता देवतेन्द्रोऽस्यसीन्द्रो देवता इन्द्रो देवता देवतेन्द्र इन्द्रो देवता ककुत् देवतेन्द्र इन्द्रो देवता ककुत् देवता देवता ककुच्छन्दश्छन्दः ककुद्देवता देवता ककुच्छन्दः ककुच्छन्दश्छन्दः ककुच्छन्द उक्थानामुक्थानां छन्दः ककुच्छन्द उक्थानां छन्द उक्थानां छन्दश्छन्द उक्थानां पात्रमुक्थानां छन्दश्छन्द उक्थानां पात्रम् उक्थानां पात्रमुक्थानामुक्थानां पात्रमस्यसि पात्रमुक्थानामुक्थानां पात्रमसि पात्रमस्यसि पात्रं पात्रमसि पृथिव्यसि पात्रं पात्रमसि पृथिवी असि पृथिव्यस्यति पृथिवी देवता पृथिव्यस्यति पृथिवी देवता पृथिवी देवता पृथिवी देवता विराट् देवता पृथिवी देवता विराट् देवता विराट् छन्दश्छन्दो विराट् देवता विराट् छन्दः
विराट छन्दश्छन्दो विराट विराट छन्दो ध्रुवस्य ध्रुवस्य छन्दो विराट विराट छन्दो ध्रुवस्य विराटिति विराट छन्दो ध्रुवस्य ध्रुवस्य छन्दश्छन्दो ध्रुवस्य पात्रं पात्रं ध्रुवस्य छन्दश्छन्दो ध्रुवस्य पात्रं ध्रुवस्य पात्रं पात्रं ध्रुवस्य ध्रुवस्य पात्रमस्यसि पात्रं ध्रुवस्य ध्रुवस्य पात्रमसि पात्रमस्यसि पात्रं पात्रमसि असीत्यसि शतमानं भवति शतायुः पुरुषस्यतेन्द्रियः आयुष्येवेन्द्रिये प्रतिष्ठति हरिः ओम्
Oh